धनस्य प्रतिप्राप्तिः कस्मिंश्चित् ग्रामे पूर्वं श्रीरामः धर्मराजश्चेति उभौ स्नेहितौ आस्ताम्। तयोः धर्मराजः स्नेहप्रियः, श्रीरामः तावत् कृपणः। धर्मराजस्य अपत्यं न आसीत्, अतः सः कदाचित् निश्चितवान् यत् तीर्थयात्रा करणीया इति। तस्य समीपे 200 सुवर्णनाणकानि आसन्। सः प्रयाणव्ययार्थं 100 सुवर्णनाणकानि रक्षन् निश्चितवान् यत् अवशिष्टानि 100 सुवर्णनाणकानि कुत्रापि सुरक्षिततया रक्षणीयानि इति। किन्तु तथा रक्षणार्थं योग्यं स्थलम् अपश्यन् सः एतद्विषये मित्रस्य अभिप्रायं पृष्टवान्। भवदीयं धनं कदाचित् मद्गृहे रक्षेयम्, किन्तु तत्र चौर्यभीतिः व्ययभीतिः च अस्ति एव। अतः ग्रामात् बहिः कुत्रापि वृक्षमूले गर्ते धनं स्थापितं चेत् यात्रां समाप्य प्रत्यागत्य धनं प्रतिस्वीकर्तुं शक्यते इति सूचितवान् श्रीरामः। धर्मराजाय एषा सूचना अरोचत। दिने धनं यदि गर्ते स्थाप्येत तर्हि कोऽपि पश्येत् धनम् अपहरेत् च। अतः रात्रौ गत्वा धनस्य स्थापनं वरम् इति निश्चितवान् धर्मराजः। किन्तु रात्रौ एकाकितया गन्तुं भीतिः तस्य। अतः सः आत्मना सह श्रीरामं नीत्वा वटवृक्षमूले गर्तं कृत्वा धनं संस्थाप्य गर्तं मृत्तिकया पूरयित्वा गृहं प्रत्यागत्य शयनं कृतवान्। अनन्तरदिने पत्न्या सह तीर्थयात्रार्थं प्रस्थितवान् च। रात्रौ विलम्बेन गृहम् आगतं श्रीरामं विलम्बकारणं पृष्टवती तदीया पत्नी स्वर्णाम्बा। श्रीरामः वस्तुस्थितिम् उक्तवान्। तदा दुराशाग्रस्ता तस्य पत्नी उक्तवती भवान् गृहं प्रति तत् धनम् आनयतु इति। श्रीरामः एतत् न अङ्गीकृतवान्। तदा स्वर्णाम्बा दृढस्वरेण उक्तवती यदि भवान् तत् धनं न आनेयत् तर्हि अहं कूपे पतन्ती आत्महत्यां कुर्याम् इति। अनन्यगतिकः श्रीरामः वटवृक्षसमीपं गत्वा खननेन धनपात्रं भूमितः स्वीकृत्य गृहं प्रत्यागतवान्। तेन धनेन आभरणानि कारयित्वा सन्तोषेण धरन्ती दिनानि यापितवती स्वर्णाम्बा। वर्षानन्तरं धर्मराजः काशीयात्रां समाप्य गृहं प्रत्यागत्य वटवृक्षसमीपं गत्वा धनपात्रम् अन्विष्टवान्। किन्तु तत्र धनं न आसीत्। किं प्रवृत्तं स्यात् इति जानन् धर्मराजः ग्रामाधिकारिणः समीपं गत्वा प्रवृत्तं सर्वं निवेदितवान्। सर्वं श्रुत्वा ग्रामाधिकारी वञ्चकः श्रीरामः भवतः प्रश्नानन्तरम् अपि धनस्वीकरणापराधं न अङ्गीकुर्यात्। वस्तुतः तु वटवृक्षमूले धनं स्थापितम् इत्यत्र साक्ष्यम् एव नास्ति। अतः एतदर्थम् अन्यः एव उपायः चिन्तनीयः इति उक्त्वा धर्मराजम् एकम् उपायं बोधितवान्। ग्रामाधिकारिणः गृहात् धर्मराजः श्रीरामस्य गृहं गतवान्। धर्मराजस्य दर्शनात् श्रीरामस्य मनसि भीतिः उत्पन्ना, किन्तु धर्मराजमुखस्य दर्शनात् सः ऊहितवान् यत् धनस्य चौर्यम् इतोऽपि एतेन न ज्ञातम् इति। अतः सः धैर्येण मित्र यात्रा कथम् आसीत् इति पृष्टवान्। सर्वं सुष्ठु आसीत्, प्रस्थानमुहूर्तस्य कारणात् वा इति न जाने मया यात्रा सन्दर्भे 100 सुवर्णनाणकानि सम्पादितवान्। मया चिन्त्यते यत् पूर्वं यत्र धनं स्थापितं तत्रैव एतत् धनम् अपि स्थापनीयम् इति। धनं स्थापयित्वा रामेश्वरयात्रा करणीया इति मम सङ्कल्पः। श्वशः रात्रौ अहं भवतः गृहम् आगमिष्यामि। उभौ अपि मिलित्वा वटवृक्षसमीपं गत्वा धनं संस्थापयाम इति उक्तवान् धर्मराजः। वटवृक्षसमीपं पुनर्गमनस्य विचारः श्रीरामे भीतम् अजनयत्। तथापि सः ताम् अप्रदर्शयन् अस्तु इति स्वस्य अङ्गीकारं प्रदर्शितवान्।
धर्मराजस्य प्रतिगमनस्य अनन्तरं श्रीरामः पत्नीम् उद्दिश्य भोः महती विपत् उपस्थिता इति उक्त्वा प्रवृत्तं सर्वं निवेद्य श्वः अहं धर्मराजेन सह गच्छामि चेत् मया कृतं चौर्यं तेन ज्ञातं भविष्यति खलु इति उक्तवान्। अये सुवर्णावकाशे प्राप्ते खेदम् अनुभवति खलु भवान्? मदीयानि आभरणानि स्वर्णानि विक्रीय शतं सुवर्णनाणकानि सङ्गृह्य वटवृक्षमूले अद्यैव निक्षिप्य आगच्छतु। तद्धनं दृष्ट्वा धर्मपालः पुनरपि निःशङ्कं शतं सुवर्णनाणकानि तत्र स्थापयिष्यति। सः यदा रामेश्वरं गमिष्यति तदा वयं वृक्षमूलस्थं समग्रं धनम् आनेष्यामः इति उक्तवती स्वर्णाम्बा। श्रीरामः पत्न्या वचनम् अङ्गीकृत्य आभरणानि गृहीत्वा नगरं गत्वा तानि आधिरूपेण निक्षिप्य धनम् आनीतवान्, वटवृक्षमूले स्थापितवान् च। अनन्तरदिने रात्रौ तेन दीर्घकालं धर्मराजस्य प्रतीक्षा कृता। मध्यरात्रः अतीतः चेदपि धर्मराजः न आगतः। ततः श्रीरामः एव धर्मराजस्य गृहं गत्वा द्वारशब्दं कृतवान्। तदा धर्मराजः निद्रातः जागरणं प्राप्य उत्थाय आगत्य, किं श्रीरामवर्य, मध्यरात्रे किमर्थम् अत्र आगमनं भवतः इति पृष्टवान्। तदा श्रीरामः पृष्टवान्, रात्रौ वटवृक्षसमीपं गच्छाम इति उक्तम् आसीत् खलु भवता इति। किन्तु मया निर्णयपरिवर्तनं कृतम्, मया रामेश्वरयात्रा अग्रे कदाचित् क्रियते न इदानीम्। अतः मया एकाकिना एव वटवृक्षसमीपं गत्वा धनम् आनीतम् इति उक्तवान् धर्मराजः। प्रतिवचनं किमपि अवदन् श्रीरामः गृहं प्रत्यागत्य पत्नीं प्रवृत्तं समग्रं निवेदितवान्। तदा सुवर्णाम्बा, हा हन्त, वयं वञ्चिताः अभवाम। मम आभरणानि हस्तच्युतानि अभवन्, आधिरूपेण स्थापितानि तानि आनेतुं कुतः मया धनम् आनेतव्यम् इत्येवं वदन्ती विलपं कृतवती। समाप्तः।